हरये नमः ओं श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमो नमः प्राणायामे विनियोगः ओं भूः ओं भुवः गुं वः महानन्दभावगुं सत्यम् उमा भोज्योतिर्समृतं ब्रह्मा भूर्भुवस्वरम् अस्य श्रीभगवतो देवदेवोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य देवदेवस्य सकलब्रह्मादिमुनिगणसंसेवितस्य श्रीपद्मावतीगोदासमेत स्वर्णगिरिलक्ष्मी वेङ्कटेश्वरस्वामिनः दिव्यकृपयानुग्रहतोत्यर्थं सङ्कल्पित एवं स्वर्णकुम्भतीर्थोत्सवाराधनकर्मणि कूपाराधनाख्यं कर्म करिष्यति सङ्कल्प्य कूपेषु विरजारतेन ध्यात्वा ॐ यं विरजारत्यै नमः आगच्छागच्छेति विरजारतेन ध्यात्वा ॐ इमं मे वरुण पूर्वमकल्पयत् दिवञ्च पृथिवीञ्चान्तरिक्षमभोजवः यत्पृथिव्यागो रजस्तमान्तरिक्ष विरोधसि इमागस्तधावो वर्णः पुणात्मकमर्षणः पुनन्दुवदवः पुणादुवर्णः पुणात्मकमर्षणः एष भूतस्य भव्ये